शक्तिपुत्रा शक्तिपति शक्तमाय गणे शक्तियुक्तं न शक्तिजन्यरे चितिन चिन्तयि चित्रमुयरम् शक्तिये चिदरि चित्स्वरूपा पोचुगा जननलक्ष्यं जटिलमाकुं जगलमोहकाहळम् जगरद्रिष्टि आले पोट्टि जन्मसा भल्यम् भक्तियेगी भुक्तियेयुम् भत्रमा माटुगा। भव्यमा भर्गपुत्रा पोटुगा। आदिदेवना निन्ने आशुतोषना दियल्ण। आरप्ध कर्मं गहनतत्त्वं ग्रहजं याल् गर्ह्यमाय विचारगति गणेश्वरामाच रोगसैन्य रोधनताल् रोचकान्तरकाम रोहिताश्वशोभयोडे रोहकारकपोच वरिष्ठ मां वीलू विना विघ्नं भोगुवान् विद्ययेगी वित्तमेगी विश्वनायकपोचुगा ओ